प्रदक्षिणं कुर्वन् जीवलोकं च रक्षसि अङ्गारकग्रहोत्तिष्ठ रोगपीडोपशान्तये आरोग्यभाग्यममितं वितरन् महात्मन् रोगात् विमोचयसि सन्ततमात्मभक्तान् आनन्दमाकलय मङ्गलकारकत्वम् मेषान्त्रवाहनगुजग्रहसुप्रभातम् सूर्यस्य दक्षिणदिशामदिसंवदानः कारुण्यलोचनविशालदृशानुगृह्य त्वद्ध्यानतत्परज्ञाननृणान् करोषि मेषान्त्रवाहनगुजग्रहसुप्रभातम् मेरुप्रदक्षिणं कुर्वन् जीवलोकं च रक्षसि अङ्गारकग्रहोत्तिष्ठ रोगपीडोपशान्तये आरोग्यभाग्यममितं वितरन् महात्मन् रोगात् विमोचयसि सन्ततमात्मभक्तान् आनन्दमाकलय मङ्गलकारकत्वम् मेषान्त्रवाहनगुजग्रहसुप्रभातम् सूर्यस्य दक्षिणदिशामदिसंवदानः कारुण्यलोचनविशालदृशानुगृह्य त्वद्ध्यानतत्परज्ञाननृणान् करोषि मेषान्त्रवाहनगुजग्रहसुप्रभातम् मेरुप्रदक्षिणं कुर्वन् जीवलोकं च रक्षसि अङ्गारकग्रहोत्तिष्ठ रोगपीडोपशान्तये आरोग्यभाग्यममितं वितरन् महात्मन् रोगात् विमोचयसि सन्ततमात्मभक्तान् आनन्दमाकलय मङ्गलकारकत्वम् मेषान्त्रवाहनगुजग्रहसुप्रभातम् सूर्यस्य दक्षिणदिशामदिसंवदानः कारुण्यलोचनविशालदृशानुगृह्य त्वद्ध्यानतत्परज्ञाननृणान् करोषि मेषान्त्रवाहनगुजग्रहसुप्रभातम् मेरुप्रदक्षिणं कुर्वन् जीवलोकं च रक्षसि अङ्गारकग्रहोत्तिष्ठ रोगपीडोपशान्तये आरोग्यभाग्यममितं वितरन् महात्मन् रोगात् विमोचयसि सन्ततमात्मभक्तान् आनन्दमाकलय मङ्गलकारकत्वम् मेषान्त्रवाहनगुजग्रहसुप्रभातम् सूर्यस्य दक्षिणदिशामदिसंवदानः कारुण्यलोचनविशालदृशानुगृह्य त्वद्ध्यानतत्परज्ञाननृणान् करोषि मेषान्त्रवाहनगुजग्रहसुप्रभातम्
मेरु प्रदक्षिणं कुर्वन् जीवलोकं च रक्षसि अङ्गारकग्रहोत्तिष्ठ रोगपीडोपशान्तये आरोग्यभाग्यममितं वितरन् महात्मन् रोगात् विमोचयसि सन्ततमात्मभक्तान् आनन्दमाकलय मङ्गलकारकत्वम् मेषान्त्रवाहनगुजग्रह सुप्रभातम् सूर्यस्य दक्षिणदिशामदिसंवदानः कारुण्यलोचनविशालदृशानुगृह्य त्वध्यानतत्परज्ञाननृणान् करोषि मेषान्त्रवाहनगुजग्रह सुप्रभातम् मेरु प्रदक्षिणं कुर्वन् जीवलोकं च रक्षसि अङ्गारकग्रहोत्तिष्ठ रोगपीडोपशान्तये आरोग्यभाग्यममितं वितरन् महात्मन् रोगात् विमोचयसि सन्ततमात्मभक्तान् आनन्दमाकलय मङ्गलकारकत्वम् मेषान्त्रवाहनगुजग्रह सुप्रभातम् सूर्यस्य दक्षिणदिशामदिसंवदानः कारुण्यलोचनविशालदृशानुगृह्य त्वध्यानतत्परज्ञाननृणान् करोषि मेषान्त्रवाहनगुजग्रह सुप्रभातम् मेरु प्रदक्षिणं कुर्वन् जीवलोकं च रक्षसि अङ्गारकग्रहोत्तिष्ठ रोगपीडोपशान्तये आरोग्यभाग्यममितं वितरन् महात्मन् रोगात् विमोचयसि सन्ततमात्मभक्तान् आनन्दमाकलय मङ्गलकारकत्वम् मेषान्त्रवाहनगुजग्रह सुप्रभातम् सूर्यस्य दक्षिणदिशामदिसंवदानः कारुण्यलोचनविशालदृशानुगृह्य त्वध्यानतत्परज्ञाननृणान् करोषि मेषान्त्रवाहनगुजग्रह सुप्रभातम् मेरु प्रदक्षिणं कुर्वन् जीवलोकं च रक्षसि अङ्गारकग्रहोत्तिष्ठ रोगपीडोपशान्तये आरोग्यभाग्यममितं वितरन् महात्मन् रोगात् विमोचयसि सन्ततमात्मभक्तान् आनन्दमाकलय मङ्गलकारकत्वम् मेषान्त्रवाहनगुजग्रह सुप्रभातम् सूर्यस्य दक्षिणदिशामदिसंवदानः कारुण्यलोचनविशालदृशानुगृह्य त्वध्यानतत्परज्ञाननृणान् करोषि मेषान्त्रवाहनगुजग्रह सुप्रभातम्
मेरु प्रदक्षिणं कुर्वन् जीवलोकं च रक्षसि अङ्गारकग्रहोत्तिष्ठ रोगपीडोपशान्तये आरोग्यभाग्यममितं वितरन् महात्मन् रोगात् विमोचयसि सन्ततमात्मभक्तान् आनन्दमाकलय मङ्गलकारकत्वम् मेषान्त्रवाहनगुजग्रहसुप्रभातम् सूर्यस्य दक्षिणदिशामदिसंवदानः कारुण्यलोचनविशालदृशानुगृह्य त्वध्यानतत्परज्ञाननृणान् करोषि मेषान्त्रवाहनगुजग्रहसुप्रभातम्